श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन्नोतिभिः दसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वदः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवते अधिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रतीघाशकं हृदयं चाप्यधामघम् अधो निष्ठ्याविधस्त्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भक्त्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारग्निर्विश्वार्चिर्विश्वतोमुखः सोऽघ्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यघोर्ध्वमदश्याहीरश्मयस्तस्य सन्तता सन्धापयतु स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः नीवारशूकवत्तन्वे भेदाभास्वत्यणुपमा तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षरः परमश्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ अभ्यः सम्भूतः पृथिव्यैरस आच्छ विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विदधद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृतैः भवते अन्यः पन्था विद्यते नाय प्रजापतिः शर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् मरेर्थेनां पदमिच्छन्ति भेदसः यो देवेभ्यः दपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मेश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये
दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगादुभेषजं तन्नोऽस्तुध्यपते चतुष्पते ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाखं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगाध्यतयः शुद्धसत्त्वा ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दख्रं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्तं तत्रापि दग्धं गगनं विशोकस्तं तदुपासितव्यम्। यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्वरहेश्वरः। यदक्षरपदभ्रष्टं मात्राहीनं तयद्भवेत् तत्सर्वं संविधां देव नारायणि नमोऽस्तु ते। विसर्गबिन्दुमात्राणि अनुवादाक्षराणि च न्यूनानि चातिरिक्तानि तमस्वदा ईश्वरः। अपराधसहस्राणि क्रियन्ते हर्निशं मयः दासो इमिति मामत्वा तमस्वदा ईश्वरः। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः। हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु। श्रीगुरुभ्यो नमः। हरिः ओं। स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्।
नाटरे नटराज शिव शंभो नाटरे नटराज शिव शंभो
राम धुन लागी मोहे श्याम धुन लागी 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 लागी रे लागी मोहे राम धुन लागी लागी रे लागी मोहे राम धुन लागी राम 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 राधे श्याम धुन
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।